नमो नमः। स्वागतं भवतां सर्वेषां। दृश्यते किल? आं महोदय। अस्तु अस्तु, धन्यवादः। अद्य मन्ये 270तमः सर्गः इति मन्ये। अद्य ततः आरभ्य पठामः। मङ्गलश्लोकेन आरम्भः। ॐ श्रीगणेशाय नमः। ॐ श्री सरस्वत्यै नमः। ॐ श्री गुरुभ्यो नमः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। रामं रामानुजं सीतां भरतं भरतानुजं सुग्रीवं वायुसूनं च प्रणमामि पुनः पुनः। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने। सुप्रभाता निशा रामपूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठोत्तिष्ठ भद्रं ते गमनाय अभिरोचय। कौसल्या सुप्रजा रामपूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठ नरशार्दूल कर्तव्यं दैवमान्निकम्। उत्तिष्ठोत्तिष्ठ गोविन्द उत्तिष्ठ गरुडध्वज उत्तिष्ठ कमलाकान्त त्रैलोक्यं मङ्गलं कुरु। अकर्दममिदं तीर्थं भरद्वाज निशामया रमणीयं प्रसन्नाम्बु सन्मनुष्यमनो यथा। मा निषादप्रतिष्ठां त्वमगमः शाश्वती समाः। यत्क्रौञ्चमिथुनादेकम् अवधीः काममोहितम्। न ते वागनृता काव्ये काचिदत्र भविष्यति। कुरु रामकथां पुण्यां श्लोकबद्धां मनोरमां। स्थास्यन्ति गिरयस् सरितश्च महीतले। रामायणकथा तावत् लोकेषु प्रचरिष्यति। रामस्य च कथा यावत् त्वत्कृता प्रचरिष्यति तावत् ऊर्ध्वमधश्च त्वं मल्लोकेषु निवत्स्यसि। सूर्यस्यापि भवेत् सूर्यो यज्ञैरग्निः प्रभोः प्रभुः। श्रिया श्रीश्च भवेदग्र्या कीर्त्याः कीर्तिः क्षमा क्षमा। दैवतं दैवतानां च भूतानां भूतसत्तमः। तस्य केह्यगुणा देवी वने वाप्यथवा पुरे। 270तमः सर्गः। अत्र पश्यन्तु, गतसप्ताहान्ते 170तमः सर्गे जनककृतं स्वकुलवर्णनं, सीता भार्या भवतु एतदर्थं सुधन्वना कृतं धनुप्रेषणं, सीतयाश्च मार्गणं, सुधन्वना सह जनकयुद्धं। पूर्वकथावर्णनम्। अहं तत् न स्मरामि, परन्तु पश्यामः एकवारं किं तत्। तत्सर्वं नासीत्, तत्र केवलं कुलवर्णनम् आसीत्, वंशावलिः परम्परावलिः आसीत्। अस्तु, अग्रे 270तमे सर्गे जनकविश्वामित्रसंवादः। आश्वलायन जनकृतं गोदानम्। अस्तु, इदानीं 370तमे सर्गे रामचन्द्रादीनां नाम रामलक्ष्मणभरतशत्रुघ्नानां चतुर्णां जनकराज्ये विवाहमहोत्सववर्णनम् अस्ति अद्य। किञ्चित् मुख्यमेव अस्ति बालकाण्डे। अस्तु, सम्यक्, अग्रे गच्छामः। बालकाण्डे 270तमः सर्गः वाल्मीकिरामायणे। तमुक्तवन्तं वैदेहं विश्वामित्रो महामुनिः उवाच वचनं वीरं वसिष्ठसहितो नृपम्। कः उवाच वचनं? विश्वामित्रः उवाच महामुनिः। किमुवाच? वचनमुवाच। कम् उवाच? विश्वामित्रः कम् उवाच?
विश्वामित्रः वसिष्ठसहितः इत्युक्ते वसिष्ठेन मिलित्वा तत्र स्थित्वा कम् उवाच इत्युक्ते वैदेहम् उवाच। वैदेहं नाम जनकमहाराज, मिथिलानगरराजानं। पूर्वम् उक्तवान् किल जनकः, तम् उक्तवन्तं वैदेहं विश्वामित्रः महामुनिः उवाच वचनं वीरं, वीरं नाम जनकमहाराजः, सः तं वीरं वैदेहं वीरं वसिष्ठसहितः नृपः किल जनकः, अतः वैदेहं नृपं वीरम् इति द्वितीया विभक्तिः। वसिष्ठसहितः विश्वामित्रः महामुनिः इति प्रथमा विभक्तिः। अचिन्त्यानि अप्रमेयानि कुलानि नरपुङ्गव इति प्रशंसां करोति। कः? विश्वामित्रः। कुलानि परम्परां श्रुत्वा इक्ष्वाकूणां विदेहानां च उभयोः इति वदति। न येषां तुल्यः अस्ति कश्चन, इत्युक्ते अत्युत्तमकुलानां तुल्यः अन्यः अस्ति वा इत्युक्ते नास्ति इति अर्थः। एवम् अप्रमेयः इत्युक्ते न तुल्यः, प्रमातुं न शक्यः, न शक्यम् इति। सदृशः एवं परस्पर उत्तमोत्तम सदृशः इत्युक्ते यथा इक्ष्वाकुवंशः वंशं यथा उत्तमोत्तमः तथैव विदेहानामपि वंशपरम्परा अपि तथैव उत्तमा इति सदृशः इति। धर्मसम्बन्धः सदृशः अपि, सम्बन्धः धर्मसम्बन्धः अपि सदृशः। रूपसम्पदा तथैव रूपधनेन ते स्वरूपं तादृश उत्तमोत्तम स्वरूपमपि। रामलक्ष्मणयोः राजन् सीता च उर्मिलया सह वक्तव्यं च नरश्रेष्ठ श्रूयतां वचनं मम इति वदति। भ्राता यवियान् धर्मज्ञ एष राजा कुशध्वजः। इदानीं रामलक्ष्मणयोः विवाहः सीता ऊर्मिलाभ्यां भवति इति ज्ञातं पूर्वं, परन्तु इदानीं विश्वामित्रः किञ्चित् वदति। इदानीं वक्तव्यं च नरश्रेष्ठ श्रूयतां वचनं मम इति वदति। किं वदति विश्वामित्रः जनकम् इत्युक्ते, तव भ्राता यवियान्, भवतः कनिष्ठः भ्राता अस्ति किल, यवियान् नाम कनिष्ठः, सः धर्मज्ञः, एषः धर्मज्ञः राजा कुशध्वजः इति वदति। इत्युक्ते धर्मज्ञः इत्युक्ते सामान्यवान् नास्ति, धर्मं जानाति, धर्मपालकः इत्युक्ते तस्य वैशिष्ट्यं भवति, प्रशंसा अस्ति अत्र। अस्य धर्मात्मानः राजन् रूपेण अप्रतिमं भुवि, भुवि अपि तस्य तुल्यः अपि द्रष्टुम् अति कष्टम् इति अर्थः। सुतद्वयं नरश्रेष्ठ, तस्य अपि कुशध्वजस्य अपि सुताद्वयं वर्तते, नाम पुत्रीद्वयम् अस्ति कुशध्वजस्य अपि। माण्डवी श्रुतकीर्तिः इति मन्ये, उभय पुत्रीद्वयम् अस्ति। श्रुतकीर्ति माण्डवी श्रुतकीर्ति इति मन्ये। सुताद्वयं नरश्रेष्ठ पत्न्यर्थं वरयामहे, भरतस्य कुमारस्य शत्रुघ्नस्य च धीमतः इति बहु उत्तमं वाक्यमस्ति एतत् विश्वामित्रस्य। किमर्थम् इत्युक्ते सः जानाति कुलस्य सदृशः उत्तमोत्तमकुलानां सम्बन्धः लोककल्याणार्थमिति सः विश्वामित्रः जानाति। यत् कुर्वन्ति विश्वामित्रः वा वसिष्ठः वा, ते सर्वदा लोककल्याणार्थमेव कुर्वन्ति ते। इदानीं वाल्मीकि रामायणं रचयति चेत् लोककल्याणार्थम्, अस्माकमपि कल्याणार्थमेव, तथैव ते कुर्वन्ति कार्यम्। अस्तु, वरयेते इति तथा वरम् इति चिन्तयित्वा वदति।
हे राजन् तयोरर्थे कयोरर्थे भरत शत्रुघ्नयोः अर्थे सुताद्वयं पत्न्यर्थं भवतु इति वदति। पुत्राः इदानीं किम् अभवत् चतुर्णामपि पुत्राणां विवाहः भवतु इति अर्थः अस्ति। पुत्राः दशरथस्य इमे इत्युक्ते एते पुत्राः रूपयौवनशालिनः रूपेण यौवनेन अपि उत्तमयुक्ताः लोकपालसमाः इत्युक्ते यथा देवतुल्यपराक्रमाः सर्वे अपि लोकपालाः भवन्ति न केवलं वीर्येण धैर्येण अपि पालनसामर्थ्यमपि धर्मज्ञानेन सर्वैः गुणैः युक्ताः ते इति उभयोरपि राजेन्द्र सम्बन्धेन उभयोः नाम उभयोः कुलयोः सम्बन्धेन अनुबध्यताम् इति अस्ति। एवं उभयोः कुले उभयोः सम्बन्धेन अनुबध्यतां सम्बन्धम् अतीव अनुबन्धनं भवतु सम्बन्धस्य इति वदति। इत्युक्ते दृढीकरणम् अनुबध्यताम् इत्युक्ते इतोपि दृढीकरं भवतु इति अत्यन्तं दृढम् इत्येव अनुबध्यताम्। इक्ष्वाकुकुलम् अव्यग्रं भवतः पुण्यकर्मणः इति। विश्वामित्रवच श्रुत्वा वसिष्ठस्य मते तदा विश्वामित्र यत् वदति वसिष्ठस्य अपि मतिः तथैव अस्ति इति स्पष्टम् अत्र मते तदा। जनकः प्राञ्जलिर्वाक्यमुवाच मुनिपुङ्गवौ नाम जनकः प्राञ्जलिर्भूत्वा भक्त्या मुनिपुङ्गवौ उवाच नाम विश्वामित्रमपि वसिष्ठमपि उभौ अपि वदति किं वदति आहा कुलं धन्यम् इदं मन्ये इति वदति। स्वस्य कुलमपि धन्यमिति मन्यते इत्युक्ते सः सन्तुष्टः इति अङ्गीकरोति इति अर्थः अस्ति। प्रस्तावम् अङ्गीकरोति। कुलं धन्यम् इदं मन्ये येषां तौ मुनिपुङ्गवौ यत्र तौ मुनिपुङ्गवौ तत्र कुलं धन्यमेव भवति इति तयोः प्रशंसां करोति विश्वामित्रवसिष्ठयोः। इदानीं कुल सदृशं कुलसम्बन्धं कुलसम्बन्धमपि परस्परसदृशम् इत्युक्ते इक्ष्वाकुवंशः कियान् उत्तमः अस्ति इत्युक्ते यथा विदेहकुलमिव विदेहानां कुलमिव तथैव मिथिला राजपरम्परायाः कुलं कथम् उत्तमोत्तमम् इत्युक्ते यथा इक्ष्वाकुवंशः एवं परस्परसदृशम् इति कुलसम्बन्धम् अपि अतीव उत्तमम् इति मत्वा किं वदति यद् आज्ञापयतः स्वयम् इति वदति। इत्युक्ते इदानीम् आज्ञा इतीव चिन्तयति इत्युक्ते उत्तमवचनं ते वदन्ति ज्येष्ठाः श्रेष्ठाः मुनिपुङ्गवाः इति उक्त्वा भक्त्या प्राञ्जलिर्भूत्वा तथा वदति। एवमेव रामायणे भवति कथं ते परस्परं सम्भाषणं कुर्वन्ति भक्त्या गौरवेण कथं ते इति अतीव सुन्दरम् अस्ति रामायणे। एतत् पठित्वा अस्माकमपि जीवने परिवर्तनं भवति परस्पर सम्भाषणसमये व्यवहारसमये अपि अति उत्तमम् अस्ति। एवं भवतु भद्रं वः कुशध्वजसुते इमे भद्रं वः भवतां सर्वेषामपि मङ्गलं कुशध्वजसुते इमे पत्न्यौ भजेतां सहितौ शत्रुघ्न भरतौ उभौ अपि द्वे पुत्र्यौ द्वे सुते इमे पत्न्यौ भजेतां नाम तथा ते भजतां सेवताम् इति सहितौ शत्रुघ्न भरत उभौ इति एकान्ना एकदिनेन एव राजपुत्रीणां चतस्रूणां नाम सीता ऊर्मिला माण्डवी श्रुतकीर्तिः इति चतस्रूणां महामुने पाणीन् गृह्णन्तु चत्वारः राजपुत्राः महाबलाः
के ते चत्वारः राम लक्ष्मण भरत शत्रुघ्नाः राजपुत्राः कासां पाणीन् गृह्णन्तु चत्वारः राजपुत्राः कासां पाणीन् गृह्णन्तु चतस्रूणां राजपुत्रीणाम् इति वाक्यम् उत्तरे दिवसे ब्रह्मन् फल्गुनीभ्यां मनीषिणः वैवाहिकं प्रशंसन्ति भगो यत्र प्रजापतिः उत्तम मुहूर्तकालं कदा इत्युक्ते उत्तरफाल्गुन दिवसे तस्मिन् दिने मनीषिणः एवं विद्वांसः किं वदन्ति मनीषिणां विद्वांसः किं वदन्ति वैवाहिकं तत्तु उत्तम मुहूर्तम् इति प्रशंसन्ति यत्र भगः प्रजापतिः एव तत्र सेवते इति एवम् उक्त्वा वचः सौम्यं प्रत्युत्थाय कृताञ्जलिः मुनिवरौ राजा जनकः वाक्यम् अब्रवीत् इदानीं विश्वामित्र स्वच श्रुत्वा वसिष्ठस्य मतितः जनकः प्राञ्जलिर्भूत्वा तत् वदति एवम् उक्त्वा वचः सौम्यं प्रत्युत्थाय कृत एवम् उक्त्वा राजा जनकः उत्थाय कृताञ्जलिः उभौ मुनिवरौ वाक्यमिदम् अब्रवीत् परः धर्मः कृतः मह्यं शिष्यः अस्मि भवतोः तथा इति वदति इत्युक्ते अतीव तस्य भक्तिभावं वर्धते किमर्थम् इत्युक्ते परः धर्मः अत्युत्तमधर्मः कृतः इदानीं मह्यम् इति जनकस्य सन्तोषस्य अन्तमेव नास्ति तस्य इमानि आसन् मुख्यानि आस्यतां मुनिपुङ्गवौ इमानि आसनमुख्यानि इत्युक्ते श्रेष्ठ आसनानि उद्दिश्य वदति अत्र कृपया उपविशन्तु इति सत्कारपूर्वं वदति जनकमहाराजः उभौ मुनिवरौ तथा सत्कारपूर्वम् अत्र उपविश्यताम् आस्यताम् इत्युक्ते अत्र उपविश्यताम् इति सत्कारं करोति अनन्तरं यथा दशरथस्य इयं तथा अयोध्या पुरी मम प्रभुत्वे नास्ति सन्देहः यथार्हं कर्तुमर्हत इदानीं सः किं चिन्तयति इदानीं बन्धः अभवत् अनुबन्धः उभयोः सम्बन्धः अभवत् किल तथा तस्य चिन्तनं परिवर्तितम् इत्युक्ते इदानीं दशरथस्य एव मिथिलानगरं यथा मम अयोध्यापुरी अपि मम एव इदानीम् इति चिन्तयति सः इत्युक्ते एतत् भवतः गृहमेव इति चिन्तयति इदानीं जनकः प्रभुत्वे नास्ति सन्देहः यथार्हं कर्तुमर्हत अत्र भवन्तः अपि प्रभुत्वं भजन्ते इति यथार्हं कर्तुमर्हत यथा भवतामपि आज्ञापयितुम् इदानीं शक्नुवन्ति भवन्तः इति चिन्तयति सः जनकः महाराजः तथा ब्रुवति वैदेहे जनके रघुनन्दनः राजा दशरथः हृष्टः प्रत्युवाच महीपतिं पश्यन्तु तेषाम् उभयोः संवादं पश्यन्तु कथं वर्धमानः एव अस्ति सन्तोषः वर्धमानः एव अस्ति आदरः परस्परम् एवं भवति कथं परस्पर आदरणवर्धनं भवति इति अत्र राजा दशरथ हृष्टः प्रत्युवाच महीपतिं युवां नाम जनकः तस्य भ्राता युवाम् असङ्ख्येयगुणैः भ्रातरौ मिथिलेश्वरौ ऋषयः राजसंघाश्च भवद्भ्याम् अभिपूजिताः उभौ भ्रातरौ सामान्यौ न असङ्ख्येयगुणैः युक्तौ भवन्तौ इति वदति इत्युक्ते उत्तमोत्तमगुणैः अनेकैः गुणैः इति वदति असङ्ख्येयगुणैः पुनः भवन्तौ सर्वदा ऋषीन् राजसंगान् सर्वदा अभिपूजयन्ति इति वदति एवं ऋषयः राजसंगाश्च भवद्भ्याम् अभिपूजिताः सर्वदा तेन किं भवति उत्तमोत्तमगुणाः प्राप्नुवन्ति किल गुणान् प्राप्नुवन्ति तौ प्राप्नुतः तौ इति अर्थः
स्वस्ति प्राप्नुहि भद्रं ते गमिष्यामः स्वमालयम्। इदानीं स्वस्ति प्राप्नुहि मङ्गलं भवतु, स्वस्ति प्राप्नोतु। इदानीं यत्र कुटीरं भवति तत्र मिथिलानगरे तत्र स्वम् आलयं गमिष्यामः इत्युक्ते रात्रिः सञ्जाता इति, सायङ्कालं श्राद्धकर्माणि विधिवद् विधास्य इति च अब्रवीत्। इदानीं सर्वाणि कर्माणि, वैवाहिककर्माणि यत् भवति अग्रे, श्राद्धकर्माणि विधिवत् इत्यादि क्रमशः यत् भवति तत्सर्वं वयं कुर्मः इति दशरथः अपि वदति। तम् आपृष्ट्वा, आपृच्छति इत्युक्ते अनुज्ञां प्राप्य गच्छति गृहं प्रति, यत्र स्वस्य यत् तत्र कल्पितमस्ति मिथिलानगरे। तं नरपतिं जनकं राजा दशरथः तदा मुनीन्द्रौ तौ पुरस्कृत्य, नाम मुनीन्द्रौ तौ पुरस्कृत्य जगाम आशु महायशाः। महायशाः दशरथः गच्छति, शीघ्रं गच्छति इत्युक्ते इदानीम् अग्रे कार्यं कुर्मः, सम्बन्धः इदानीं दृढः, अग्रे वैवाहिककार्यं कुर्मः इति ते चिन्तयित्वा ततः गच्छन्ति। स गत्वा निलयं राजा श्राद्धं कृत्वा विधानतः, यत् विधानमस्ति, यत् करणीयमस्ति तत् सर्वं प्रभाते काल्यं, काल्यम् इत्युक्ते प्रातःकाले एव, काल्यं प्रभातसमये प्रातःकाले उत्थाय, काल्यम् उत्थाय इत्युक्ते अतीव उषःकाले रात्र्यां विदितायां तस्मिन्नेव उत्थाय चक्रे करोति स्म। किं करोति? गोदानमुत्तमम्, एतदपि विधानमस्ति, गोदानमुत्तमं कार्यमिति। गवां शतसहस्रं च ब्राह्मणेभ्यः नराधिपः एकैकशः ददौ राजा पुत्रान् उद्दिश्य धर्मतः। एकैकं पुत्रम् उद्दिश्य शतसहस्रं ब्राह्मणेभ्यः गवां शतसहस्रं, लक्षं गवां लक्षं तथा लक्षः ददाति स्म राजा दशरथ, नाम 400 इति अर्थः गवाम्। न केवलं गावः, सुवर्णशृङ्गः अपि, शृङ्गमध्ये सुवर्ण अलङ्कारं कृत्वा सम्पन्नाः सवत्साः अपि, वत्सयुक्ताः अपि, कांस्यदोहनाः अपि, यत्र क्षीरं प्राप्तुं तत्र दोहनपात्राणि अपि, गवां शतसहस्राणि 4 पुरुषशबः, एवं वित्तम् अन्यच्च सुबहु, नाम सुबहु धनं तत्र द्विजेभ्यः ब्राह्मणेभ्यः ददाति स्म रघुनन्दनः नाम दशरथः। ददौ गोदानमुद्दिश्य पुत्राणां पुत्रवत्सलः। किमर्थम् एवं करोति इत्युक्ते पुत्रवत्सलः, प्रियम् अतीव भवति राम लक्ष्मण भरत शत्रुघ्नानाम् अतीव पुत्राणां पुत्रवात्सल्यकारणेन एवं दानं करोति। पुनः सन्तोषवार्ता अपि, सः दशरथः सुतैः कृतगोदानैः, इदानीं सुताः रामलक्ष्मणभरतशत्रुघ्नाः कृतगोदनाः किल, गोदानाः किल, दानं ते पुत्राः कृतवन्तः किल, एवं कृतगोदानैः सुतैः पुत्रैः वृतः, नाम परितः पुत्राः भवन्ति दशरथस्य परितः। सन् नाम तथा सन् दशरथः, नृपतिः नाम दशरथः तदा लोकपालैः इव आभाति प्रजापतिः सौम्यः। यथा ब्रह्मा लोकपालैः आवृतः भवति, आभाति, आभाति नाम प्रकाशते, तथा दशरथः अपि प्रकाशते। यदा रामलक्ष्मणभरतशत्रुघ्नः तस्य परितः भवति, सः अपि तथैव प्रकाशते, आभाति, यथा ब्रह्मा प्रकाशते लोकपालैः। अग्रे गच्छामः। 73तमः सर्गः। यस्मिंस्तु दिवसे राजा चक्रे गोदानमुत्तमं, तस्मिंस्तु दिवसे वीरः
युधाजित् समुपेयिवान् यस्मिन् दिने राजा करोति स्म गोदानम् अत्युत्तमं तस्मिन्नेव दिने युधाजित् वीरः आगच्छति। युधाजित् इत्युक्ते कैकेयी कैकेय्याः भ्राता नाम भरतस्य माता कैकेयी किल। कैकेय्याः भ्राता युधाजित् नाम मातुलः, भरतमातुलः, एषः भरतस्य मातुलः। अत्र अस्ति वर्णनं। पुत्रः केकयराजस्य साक्षात् भरतमातुलः दृष्ट्वा पृष्ट्वा च कुशलं, कुशलं पृष्ट्वा इत्युक्ते अनामयं पृष्ट्वा राजानम् इदम् अब्रवीत्, नाम दशरथम् इदम् अब्रवीत्। केकयाधिपति राजा स्नेहात् कुशलम् अब्रवीत्, नाम केकयाधिपति स्नेहात् कुशलं पृच्छति। येषां कुशलं कुशलकामोऽसि भवान् अपि येषां कुशलं पृच्छति तेषामपि सम्प्रति अनामयम् इति वदति। एतत् अतीव मुख्यं पदमस्ति अस्माकमपि सर्वेषाम्। अस्माकमपि यदि भवतां सर्वेषां कश्चित् पृच्छति सर्वं कुशलं वा इति पृच्छति चेत् तत्र एतत् उत्तरमस्ति, आम् आम् अनामयं, सर्वम् अनामयम् इति। इत्युक्ते सर्वम् आरोग्यकरं, सर्वं कुशलम् इति अर्थः अस्ति। सम्प्रति अनामयम् इत्युक्ते इदानीं सर्वं कुशलम् इति अपि समीचीनम् उत्तरम् अस्ति। एतत् अतीव सुन्दरम् अस्ति एतत् वाक्यं। भवान् कथम् अस्ति इत्युक्ते सम्प्रति अनामयम् इति अपि वक्तुं शक्नुमः। इत्युक्ते इदानीं सर्वम् अनामयम् इत्युक्ते आरोग्यकरं, कुशलम् इत्यादिकम्। स्वश्रियं मम राजेन्द्र द्रष्टुकामः महीपतिः। स्वश्रियम् इत्युक्ते मम श्वश्रु इत्युक्ते कैकेयी भगिन्याः पुत्रं द्रष्टुकामः इत्युक्ते भरतं द्रष्टुकामः महीपतिः, तदर्थम् उपयातः अहम् अयोध्यां रघुनन्दन। अहं वस्तुतया अयोध्याम् आगतवान्। श्रुत्वा तु अहम् अयोध्यायां विवाहार्थं तव आत्मजान् मिथिलाम् उपयातान्। भवन्तः सर्वे मिथिलानगरं गतवन्तः इति श्रुत्वा, कुत्र श्रुत्वा? अयोध्यायां श्रुत्वा अहं तत्र आसम्, अयोध्यां गतवान्। तत्र श्रुत्वा तु अहम् अयोध्यायां विवाहार्थं तव आत्मजान् मिथिलाम् उपयातान् तु त्वया सह महीपते, त्वया सह पुत्राः गतवन्तः इति श्रुत्वा त्वरया अभ्युपयातः अहं। त्वरया अहं किं कृतवान्? अयोध्यातः मिथिलानगरम् आगतवान् इति वदति। किमर्थं? द्रष्टुकामः स्वसुः सुतं, स्वसा भगिनी स्वसुः भगिन्याः सुतं नाम भरतम्। अथ राजा दशरथः प्रियातिथिम् उपस्थितम्, अतिथिः किल, प्रिय अतिथिः उपस्थितं दृष्ट्वा परमसत्कारैः पूजनार्हम् अपूजयत्। पूजयित्वा ततः ताम् उषितौ रात्रिं सह पुत्रैः महात्मभिः तत्र निवासं रात्रिं कृतवन्तः। प्रभाते पुनरुत्थाय, पुनः प्रभाते उत्थाय कृत्वा कर्मणि तत्त्ववित्, ज्ञानवन्तः ते तत्त्ववित् दशरथः कर्माणि कृत्वा ऋषीन् तदा पुरस्कृत्य, ऋषयः अपि अग्रे भवन्ति नाम आदरपूर्वकं कार्यं यथा यथा करोति तदा अहमेव राजा, अहमेव अग्रे करोमि इति न, ये उत्तमाः भवन्ति ते अग्रे, तान् अग्रे कृत्वा तथा ते विनयपूर्वकं कार्यं कुर्वन्ति। यद्यपि बलम् अस्ति तथापि विनयपूर्वकं कार्यं कुर्वन्ति। पुरस्कृत्वा यज्ञवाटम् उपागमत्, यज्ञवाटम् उपागमत्। युक्ते मुहूर्ते विजये सर्वाभरणभूषितैः भ्रातृभिः सहितः रामः कृतकौतुकमङ्गलः। रामः कृतकौतुकमङ्गलः नाम यत् यत् भूषणं मङ्गलं यत् यत् करणीयं भवति
तत् सर्वं कृतं, तस्य अलङ्कारं, मङ्गलकरणं, सर्वाभरणभूषितम्, एवं सर्वं श्रीरामः तत्सर्वम् इदानीं तस्य अभवत् इति अर्थः। कैः सह अस्ति श्रीरामः इत्युक्ते भ्रातृभिः सहितः, नाम लक्ष्मणभरतशत्रुघ्नैः सह। वसिष्ठं च पुरस्कृत्य, अग्रे वसिष्ठः अस्ति। अत्र वर्णनं पश्यन्तु वाल्मीकेः, एतेन अस्माकं निमज्जनं भवति कथासु। वसिष्ठं तु पुरस्कृत्य महर्षीन् अपरान् अपि, न केवलं वसिष्ठं, महर्षीन् अपरान् अपि पुरस्कृत्य अग्रे कृत्वा वसिष्ठः भगवान् एत्य, नाम गत्वा वैदेहम् इदम् अब्रवीत्। अग्रे गत्वा वसिष्ठः, प्रथमं वसिष्ठः अग्रे गच्छति, तस्य वचनं सर्वदा यत् वक्तव्यं तद् वदति सः, अतः सः एव अग्रे भवति। वैदेहमिदम् अब्रवीत्, अत्र परस्परसम्भाषणं पश्यन्तु भवन्तः सर्वे, अतीव उत्तमोत्तमम् अस्ति एतत्। वैदेहमिदम् अब्रवीत्, किं वदति वसिष्ठः? राजा दशरथः राजन् कृतकौतुकमङ्गलैः पुत्रैः नरवरश्रेष्ठः, नरवर श्रेष्ठः दातारम् अभिकाङ्क्षते इति वदति। सुन्दरम् एतत् वाक्यं पश्यन्तु। राजा दशरथः कैः सह अस्ति इदानीं? पुत्रैः सह। पुत्राः कथं सन्ति इत्युक्ते कृत कौतुकमङ्गलैः। हे राजन्, हे नरवर, नाम नराणां श्रेष्ठः, एषः जनकः नरवर, नाम नराणां श्रेष्ठः। पुनः दशरथः अपि श्रेष्ठः। श्रेष्ठः इदानीं किम् अभिकाङ्क्षते दशरथः? दातारम् अभिकाङ्क्षते। दाता कः? दाता इत्युक्ते तथा वदन्ति, भवान् एव दाता इति वदन्ति। इदानीं वसिष्ठः आगत्य जनकं वदति। इदानीं जनकः किं वदति पश्यन्तु अग्रे। दातारम् अभिकाङ्क्षते इत्युक्ते आदरपूर्वकं वचनम् एतत्। इत्युक्ते भवान् दाता, दशरथः विनयेन स्वीकरोति यत् भवान् ददाति इति विनयपूर्वकं वचनम् एतत्, आदरणपूर्वकमपि। अग्रे किं वदति? जनकः किं वदति? दातृप्रतिग्रहीतृभ्यां सर्वार्थाः सम्भवन्ति हि, स्वधर्मं प्रतिपद्यस्व कृत्वा वैवाह्यमुत्तमम् इत्युक्तः वसिष्ठेन महात्मना प्रत्युवाच महातेजा वाक्यं परमधर्मवित्। इदानीं स्वधर्मं प्रतिपद्यस्व इति वदति, नाम दातृप्रतिगृहीतृभ्यां सर्वार्थाः सम्भवन्ति इत्युक्ते उभाभ्यामपि समानरीत्या सः वदति। इत्युक्तः परमोदारः वसिष्ठेन महात्मना प्रत्युवाच महातेजा वाक्यं परमधर्मवित्। इदानीं वसिष्ठः किं वदति? दातृप्रतिगृहीतृभ्यां सर्वार्थाः सम्भवन्ति किल इति वदति वसिष्ठः। नाम दाता कः? जनकः। प्रतिगृहीता कः? प्रतिगृहीता कः? दशरथः। एवं उभाभ्यामपि दातृप्रतिगृहीतृभ्यां किं भवति इत्युक्ते किं सम्भवन्ति इत्युक्ते सर्वार्थाः सम्भवन्ति। सर्वं यत् यत् भवितव्यं भवति, उत्तम अर्थाः, उत्तमप्रयोजनं सर्वं सम्भवति इति वदति। स्वधर्मं प्रतिपद्यस्व, यत् यत् करणीयं भवति, वैवाह्यम् उत्तमं कार्यं यत् यत् करणीयं भवति तत्सर्वं स्वधर्मं प्रतिपद्यस्व कृत्वा तत् एतत् वैवाह्यं कार्यं कृत्वा भवान् किं करोतु? स्वधर्मं कार्यं करोतु इति वदति। नाम एतत् स्वधर्मं कार्यम्, अतः एतत् कर्तुमर्हति इति वदति वसिष्ठः। इत्युक्तः कः उक्तः एतत् सर्वं? जनकः वसिष्ठेन। परमोदारः वसिष्ठेन इत्युक्तः जनकः
वसिष्ठेन महात्मना प्रत्युवाच महातेज वाक्यं परमधर्मवित्। इदानीं पश्यतु, जनकः किं वदति इति पश्यतु। इदानीम् एतादृश उत्तमवाक्यं वसिष्ठेन विनयेन उक्तं किल। अत्र पश्यतु, आश्चर्यमस्ति एतत्। जनकः कथं वदति, कः स्थितः प्रतिहारः इति वदति, मे कस्य आज्ञां सम्प्रतीक्षते इति वदति, स्वगृहे को विचारः अस्ति, यथा राज्यम् इदं तव इति वदति। नाम अत्र कः स्थितः प्रतिहारः इत्युक्ते द्वारपालकः अत्र नास्ति, एतत् सर्वं भवतां गृहमेव इति वदति। भवतः गृहे अत्र कः विचारः, किं संकोचं किम् अस्ति कर्तुं, कस्य आज्ञां सम्प्रतीक्षते इति वदति। इत्युक्ते किमर्थं भवन्तः एतत् विनयेन पृच्छन्ति, आज्ञां स्वीकर्तुम् इच्छन्ति, एतत् सर्वं किम् इति वदति जनकः। नाम तस्य भावं पश्यन्तु भवन्तः। इदानीम् अस्माकं सर्वम् एकमेव कुटुम्बम् अभवत् किल इति भावः अस्ति अत्र। कः अस्ति स्थितः द्वारपालकः, प्रतिहार इत्युक्ते द्वारपालकः कः अस्ति अत्र स्थितः, कस्य आज्ञां, मम कुत्र द्वारपालकः कः अस्ति, कस्य आज्ञां सम्प्रतीक्षते भवन्तः, कस्य आज्ञां निरीक्षन्ते, यत् भवन्तः कर्तुम् इच्छन्ति अत्र कर्तुं शक्नुवन्ति भवन्तः इति वदति। स्वगृहे इत्युक्ते भवतः गृहमेव एतत्, कः विचारः, अत्र विचारमपि कर्तुं किम् आवश्यकं, यथा राज्यं तव, यथा भवतः अयोध्या राज्यमस्ति, मिथिला राज्यमपि तथैव किल इति वदति। अतीव सुन्दरम् एतत् वाक्यमपि। कृत कौतुक सर्वस्वा कृत कौतुक सर्वस्व वेदिमूलमुपागताः, वेदिमूलमुपागताः, एवं सर्वे अपि मम कन्याः, मम पुत्र्यः कन्याः कौतुक सर्वस्वाः, सर्वस्वं कृतकौतुकं नाम मङ्गलम् इत्यादिकं सर्वं यत् भूषणालङ्कारं मङ्गलं यत् करणीयं तत् सर्वं कृत्वा कन्याः इदानीं वेदिमूलम् उपागताः। यत्र वेदिका भवति तत्र आगताः। मुनिश्रेष्ठः, कथं ते दीप्ताः इव विराजन्ते, पश्यतु, वह्नेरिव अर्चिषः, यथा अग्निस्वरूपाः दीप्ताः भवन्ति तथा कन्याः मम तथा आगताः अत्र इति। अग्नेः अर्चिषः इव दीप्ताः ताः इति वदति। सद्यः इत्युक्ते शीघ्रमेव, अहं त्वत् प्रतीक्षः अस्मि इत्युक्ते अहं सिद्धः अस्मि, त्वत् प्रतीक्षः अस्मि इत्युक्ते भवतामेव प्रतीक्षां करोमि। वेद्याम् अस्यां प्रतिष्ठितः, वेद्याम् इत्युक्ते वेदिकां, तत्र वेदिकायाम् अस्यां प्रतिष्ठितः, अविघ्नं क्रियतां सर्वं किमर्थं हि विलम्ब्यते, इदानीं कुर्मः, शीघ्रं कार्यं कुर्मः इति वदति। नाम सिद्धः अस्मि, अग्रे गच्छामः इति अर्थः अस्ति। तद्वाक्यं जनकेन उक्तं श्रुत्वा दशरथः तदा प्रवेशयति स्म सुतान् सर्वान् ऋषिगणान् अपि, सुतान् अपि वेदिकां प्रवेशयति, ऋषिगणान् अपि। ततो राजा विदेहानां वसिष्ठमिदमब्रवीत्। राजा दशरथः वसिष्ठं, विदेहानां राजा नाम जनकः, इदानीं विदेहानां राजा कः, जनकः। कं वदति, वसिष्ठम् अब्रवीत्। किं वदति, कारयस्व ऋषे सर्वां ऋषिभिः सह धार्मिक, सर्वं यत् करणीयं भवति तत्सर्वं ऋषिभिः सह कारयतु इति वदति। रामस्य लोकरामस्य इत्युक्ते लोक आनन्दयति, लोकमेव आनन्दयति इति रामः लोकरामः। रामस्य क्रियां वैवाहिकीं प्रभो
वैवाहिकीं क्रियां नाम वैवाहिकं कार्यं करोतु इदानीम् इति वसिष्ठं प्रार्थयति जनकः। तथा इत्युक्त्वा तु जनकं वसिष्ठः भगवान् ऋषिः विश्वामित्रं पुरस्कृत्य शतानन्दं च धार्मिकं। विश्वामित्रं च शतानन्दं, तौ अपि उभौ श्रेष्ठौ किल। प्रपामध्ये, प्रपामध्ये इत्युक्ते टेंट इत्यादिकम् अलङ्कारं भवति किल, दट् that decorative place where that huge tent that is built for this event, that is prapa. प्रपा मध्ये नाम तस्मिन् मध्ये स्थले विधिवत् वेदिं कृत्वा, वेदिं नाम वेदिकां तत् मध्ये कृत्वा महातपाः अलङ्कारं तां वेदिम्, अलञ्चकार नाम अलङ्कारं कृत्वा वेदिमपि कथं गन्धपुष्पैः समन्ततः सर्वत्र सुगन्धैः पुष्पैः समन्ततः अलङ्कृतं वेदिकां सुवर्णपालिकाभिश्च नाम सुवर्णपात्राणि अपि भवन्ति, चित्रकुम्भैश्च विचित्रकुम्भैश्च साङ्कुरैः, कुम्भे अङ्कुरैः युक्तम्, अङ्कुराढ्यैः अतीव अङ्कुरैः शरावैश्च धूपपात्रैश्च सधूपकैः शङ्खपात्रैः स्रुवैः सृग्भिः पात्रैः अर्घ्यादिपूजितैः। नाम यत् आवश्यकं यज्ञकार्यं वा वैवाहिककार्यं या यत् सामग्री आवश्यकी तत् सर्वम् अत्र सिद्धम् अस्ति इति अर्थः। लाजपूर्णैश्च पात्रीभिः अक्षतैरपि संस्कृतैः सर्वमपि सिद्धमस्ति। अक्षतैः अपि सर्वं दर्भैः समैः समास्तीर्य, समास्तीर्य नाम अरेंजमेंट सर्वं तत्र उपकल्प्य विधिवत् मंत्रपूर्वकम् अग्निम् आधाय तं वेद्यां विधिमंत्र पुरस्कृतं जुहाव अग्नौ महातेजा वसिष्ठः मुनिपुंगवः। इदानीं वसिष्ठः अग्नौ जुहोति, आरंभं करोति पूजा कार्यं तत्सर्वं। ततः सीतां समानीय आनयन्ति सीतामपि सम्यक् सुसत्कृत सत्कारेण सर्वाभरणभूषितां अलङ्कृतां सीतां राम समक्षम् अग्नेः समक्षं संस्थाप्य राघवाभिमुखे तदा अभिमुखे नाम रामस्य अभिमुखे अग्निः तत्र अग्नेः समक्षं नाम तत्र यत्र वैवाहिककार्यं भवति तत्र रामः अपि सीता अपि उभौ अपि तत्र स्थितौ। तदा अब्रवीत् जनकः राजा किं जनकः अब्रवीत् कौसल्यानन्दवर्धनं नाम श्रीरामं किम् अब्रवीत् इयं सीता मम सुता सह धर्मचारी तव प्रतीच्छ चैनां भद्रं ते पाणिं गृह्णीष्व पाणिना पतिव्रता महाभागा छाया इव अनुगता सदा इति। अतीव एतत् बहु प्रसिद्धमस्ति एतत् वाक्यं। तर्हि भवन्तः अपि कृपया वदन्ति चेत् एकवारं वदामि, भवन्तः सर्वे अनुवदन्तु। जनकस्य वाक्यं बहु प्रसिद्धमस्ति भारतदेशे सर्वत्रापि। इयं सीता मम सुता सह धर्मचरी तव प्रतीच्छ नाम स्वीकरोतु इति च एनां नाम एतां भद्रं ते पाणिं गृह्णीष्व पाणिना इत्युक्ते सीतायाः पाणिं गृह्णीष्व पाणिना। एषा पतिव्रता महाभागा छाया इव अनुगता सदा इति आशीर्वचनमपि। तर्हि कृपया अनुवदन्तु। इयं सीता मम सुता सह धर्मचरी तव प्रतीच्छ चैनां भद्रं ते पाणिं गृह्णीष्व पाणिना पतिव्रता महाभागा छाया इव अनुगता सदा। वदन्तु। इयं इयं सीता मम सुता सह धर्मचरी तव
प्रतीच्छचेना भद्रं ते भद्रं ते पाणिं गृहीत्वा पाणिना पतिव्रता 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 महाभागा महाभागा एव सा अनुगता एवानुगता सदा। यदा भवन्तः वदन्ति इतोपि सुन्दरं श्रवणमपि तथैव सुन्दरं भवति यदा भवन्तः वदन्ति। इत्युक्त्वा प्राक्षिपत् राजा मन्त्रपूतं जलं तथा उक्त्वा राजा जनकः प्रक्षिपति मन्त्रपूतं जलं तत्र प्रक्षिपति। साधु साधु इति देवानां ऋषीणां वदतां तदा सर्वे अपि आहा साधु साधु इति वदन्ति सर्वे अपि। देवदुन्दुभिर्निर्घोषः पुष्पवर्षः महान् अभूत्। देवदुन्दुभिर्निर्घोषः देव वादित्रम् इत्यादिकं भवति किल तत् निर्घोषः अपि भवति। पुष्पवर्षः अपि महान् अभवत् तदानीं भवति स्म। एवं दत्वा सुतां सीताम् एवं पुत्रीं सीतां दत्वा मन्त्रोदकपुरस्कृताम् अब्रवीत् जनकः राजा हर्षेण अभिपरिप्लुतः। हर्षेण नाम सन्तोषेण। अभिपरिप्लुतः इत्युक्ते he is flooded with joy. How beautiful that sentence is. So Veera Raghavan is not muting his voice. Astu Raja Harshena Abhipariplutah Lakshmana Agacha Badram te. So idanim Janakaha Ativa Santushtam Bhutva Agre Kim vadati Lakshmana Agacha iti vadati. Badram te Urmilam Udyatam Maya Udyatam nama Siddha asti Urmila api atra प्रतीच्छ पाणिं गृह्णीष्व मा भूतकालस्य पर्ययः। मा भूतकालस्य पर्ययः इत्युक्ते शीघ्रं शीघ्रं करोतु इति वदति। हे लक्ष्मण भवान् अपि आगच्छतु। भद्रं ते ऊर्मिलाम् उद्यतां मया ऊर्मिलाम् उद्यतां प्रतीच्छ पाणिं गृह्णीष्व मा भूतकालस्य पर्ययः। तम् एवम् उक्त्वा जनकः इत्युक्ते लक्ष्मणम् एवम् उक्त्वा भरतं च अभ्यभाषत। भरतमपि वदति किं वदति गृहाण पाणिं माण्डव्याः पाणिं गृह्णातु इति वदति। पाणिना रघुनन्दन हे भरत भवान् अपि माण्डव्याः पाणिं गृह्णातु इति वदति। तदनन्तरं किं वदति जनकः शत्रुघ्नं चापि धर्मात्मा अब्रवीत् मिथिलेश्वरः। किं वदति मिथिलेश्वरः श्रुतकीर्तिः सा श्रुतकीर्तेः महाबाहो श्रुतकीर्तेः पाणिं गृह्णीष्व पाणिना इति शत्रुघ्नमपि वदति। सर्वे भवन्तः सौम्याः इत्युक्ते अतीव सुन्दराः ते चत्वारः इति। सर्वे सुचरितव्रताः। तेषां चतुर्णामपि यत् चेष्टा भवति चरितं भवति प्रवर्तनं भवति तत् सर्वं सुष्ठु सम्यक् अतीव सुन्दरम् इति वदति। पत्नीभिः सन्तु काकुत्स्थाः मा भूतकालस्य पर्ययः। मा भूतकालस्य पर्ययः इत्युक्ते इदानीं शीघ्रं शीघ्रं कुर्वन्तु। मा भूतकालस्य पर्ययः इदानीमेव कुर्वन्तु इति अर्थः अस्ति। जनकस्य वचः श्रुत्वा ते सर्वे अपि जनकस्य वचः श्रुत्वा पाणिभिः अस्पृशन् नाम पाणीन् चतस्रूणां कन्यानां पाणीन् चत्वारः पुत्राः स्पृशन्ति स्म। चत्वारः ते चतस्रूणां वसिष्ठस्य मते स्थिताः चेत् चत्वारः अपि वसिष्ठ यथा यथा वसिष्ठः भवति तथा तथा ते कुर्वन्ति इति अर्थः अस्ति। अग्निं प्रदक्षिणं कृत्वा वेदिं राजानमेव च वेदिम् अग्निं राजानमपि प्रदक्षिणं कृत्वा ऋषींश्चापि महात्मानः नाम चत्वारः सह भार्या
रघुद्वहाः ते रघुकुल उद्वहन्ति। रघुकुलम् इत्युक्ते सामान्यं नास्ति, तत् बृहत् कार्यं, तत् राज्यकार्यं, तत् ते वहन्ति चत्वारः। इदानीं सह भार्याः, इदानीं नाम विवाह सम्पूर्णम् अभवत् इति। यथा उक्तेन ततश्चक्रुः विवाहं विधिपूर्वकं विवाहः कृतवन्तः इति यथोक्तेन शास्त्रेण इति अर्थः। तदानीं किम् अभवत्? पुष्पवृष्टिः महती आसीत्। पुष्पवृष्टिः महती आसीत्। अन्तरिक्षात् सुभास्वराः, सुभास्वरा पुष्पवृष्टि, क्षम्यतां, सुभास्वरा नाम कान्तियुक्त पुष्पवृष्टिः आसीत् अन्तरिक्षात्। दिव्यदुन्दुभिर्घोषैः गीतवादित्रनिस्वनैः, दिव्य मंगल दुन्दुभिर्घोष वादित्रनिस्वनैः, वादित्रं नाम तत्र वाद्यम् इत्यादिकं वाद्यैः, निस्वनैः तत्सर्वं मंगल शब्दाः। ननृतुश्च अप्सरः, अप्सरसाः अपि, अप्सरसङ्गाः अपि नृत्यन्ति स्म तत्र। गन्धर्वाश्च जगुः कलं, जगुः इत्युक्ते गायन्ति, कलं जगुः, जगुः कलम् इत्युक्ते गन्धर्वाः अत्र अस्ति, मा भूतकालस्य पर्वः, गन्धर्वाश्च जगुः कलम् इत्युक्ते गायन्ति, कलम् इत्युक्ते मधुरस्वरं, मधुरस्वरम् अपि गन्धर्वाः गायन्ति। अप्सरसङ्गाः इत्युक्ते समूहाः नृत्यन्ति, दिव्य वाद्येन, वाद्यैः शब्दाः, मङ्गलशब्दाः अपि आगच्छन्ति। एवम् अत्र स्वरयुक्त गीतानि अपि सुमधुरं श्रूयन्ते इति, सुमधुरं श्रूयते इति विवाहे रघुमुख्यानां तत् अद्भुतम् अदृश्यत। कथम् अद्भुतं तत्र दृश्यते इत्युक्ते रघुमुख्यानां विवाहे तथा अद्भुतं कथं दृश्यते इत्युक्ते एवं पुष्पवृष्टिः महती आसीत्, अन्तरिक्षात् सुभास्वराः, सुभास्वरा दिव्यदुन्दुभिर्घोषैः गीतवादित्रनिस्वनैः नृत्यन्ति अप्सरसङ्गाः, गन्धर्वाश्च गायन्ति मधुरं सुमधुरं, विवाहे रघुमुख्यानां तद् अद्भुतम् अदृश्यत। ईदृशे वर्तमाने तु तूर्य उद्घुष्ट निनादिते। ईदृशे तूर्य नाम तत्रापि वाद्यं, तूर्यवाद्यम् अपि, उद्घुष्ट इत्युक्ते ततः उद्भवति शब्दः। त्रिहि नाम त्रिवारम्, अग्निं ते परिक्रम्य इत्युक्ते प्रदक्षिणीकृत्य प्रदक्षिणं कुर्वन्ति, त्रिवारम् अग्निम् इति। ऊहुः भार्या महौजसः, महौजसः इत्युक्ते महावीर्याः चत्वारः पुत्राः, भार्याः ऊहुः, ऊहुः इत्युक्ते विवहन्ति इति अर्थः। विवाहं सम्पूर्णं ते तथा कृतवन्तः इत्येव ऊहुः। वहति धातुः एव वसति धातुः, उवास इति यथा भवति तथैव। ऊहुः भार्या महौजसः। अथ उपकार्यं जग्मुः ते सभार्या रघुनन्दनाः, अथोपकार्यं जग्मुः ते, एवं कार्यसमाप्तिः गच्छन्ति सभार्या रघुनन्दनाः। राजापि अनुययौ पश्यन् सर्षिसङ्गः स बान्धवः। राजा अपि अनुनयौ, अनुययौ अनुगच्छति इति अर्थः। राजा अपि अनुगच्छति, पश्यन् ऋषिसङ्गः, स ऋषिसङ्गः स बान्धवः, बान्धवैः सह अपि ऋषिसङ्गैः सह अपि राजा अपि अनुगच्छति। एवं समाप्तमस्ति विवाह
तत्सर्वं समाप्तमस्ति। एवं 270तमः सर्गः 370तमः सर्गः सर्गद्वयेन अत्युत्तमम् एतत् विवाह चतुर्णामपि विवाहः समाप्तः। इदानीम् अग्रे विवाहानन्तरं किं भवति इत्युक्ते विश्वामित्रः गच्छति। इदानीं सर्वे अपि गच्छन्ति ततः। कथं तत् गच्छन्ति इति विवरणं वाल्मीकेः। एतादृशविवरणे अस्माकमपि निमज्जनं भवति। सम्यक् पश्यन्तु कथं तत्। अथ रात्र्यां व्यतीतायाम् इत्युक्ते रात्रिः व्यतीता भवति। यदा रात्रिः समाप्ता भवति तदा विश्वामित्र महामुनिः नाम प्रातःकाले एव प्रथममेव कार्यं तथा विश्वामित्र करोति इति अर्थः। आपृष्ट्वा नाम अनुज्ञां प्राप्य तौ राजानौ नाम दशरथजनकौ तौ जगाम उत्तरपर्वतं गच्छति उत्तरपर्वतं प्रति। पश्यन्तु कियत् सुन्दरमस्ति तत् वाक्यं। किमर्थम् आगतवान् विश्वामित्रः दशरथस्य समीपम्? एतावत् पर्यन्तं कार्यं समाप्य तूष्णीं गच्छति। आश्चर्यम् एतत्। एकमेव वाक्यमस्ति, किमपि न वदन्ति कथायाम्। अस्माकमेव अन्तरङ्गे एतत् भावम् आगच्छति। विश्वामित्रे गते राजा वैदेहं मिथिलाधिपम् आपृष्ट्वा एव जगामाशु राजा दशरथः पुरीम्। इदानीं सर्वं विश्वामित्र गच्छति, राजा गच्छति, एवमेव भवति कथायां। परन्तु वयं चिन्तयामश्चेत् किञ्चित् कालं किम् अभवत् एतावत् पर्यन्तम् आश्चर्यम् एतत् सर्वम्। विश्वामित्रे गते राजा वैदेहं मिथिलाधिपम् आपृष्ट्वा एव जगाम आशु राजा दशरथः पुरीं। दशरथः अपि अयोध्यां पुरीं गच्छति। अथ राजा विदेहानां ददौ कन्या धनं बहु। विदेहानां राजा किं करोति? ददाति। किं ददाति? कन्या धनं बहु। बहु कन्या धनं ददाति। कथं ददाति धनम् इत्युक्ते गवां शतसहस्राणि बहूदि मिथिलेश्वरः बहुशतसहस्राणि गवां दत्वा कम्बलानां च मुख्यानां कम्बलानां क्षौमवस्त्रं भवन्तः जानन्ति क्षौमवस्त्रं हाई क्वालिटी क्लॉथ लाइक सिल्क इत्यादिकं क्षौमवस्त्रं क्षौमान् कोटि अम्बराणि कोटिशः उत्तमोत्तम वस्त्राणां दानमपि सः करोति। एवं हस्ति अश्व रथ पादातं दिव्यरूपं स्वलंकृतं ददौ कन्याशतं दासी दासम् अनुत्तमम्। दासीनां शतं कन्याशतं दासीनां कथं दासीनाम् अपि ते शतं शतं अनेके ते कथं गच्छन्ति इत्युक्ते हस्ति नाम गजः गजानाम् अश्वानां रथानां पदातः तेषां सर्वेषां ते वहन्ति सर्वान् अपि। तथा वाहनानि अपि गच्छन्ति धनमपि गच्छन्ति। एवं दिव्यरूपं स्वलंकृतं दासीनां दासीदासम् अनुत्तमं तत्सर्वं ददाति इति अर्थः। न केवलं तत् हिरण्यस्य सुवर्णस्य अपि अतीव बहु धनं ददाति। मुक्तानाम् इत्युक्ते पर्ल्स् पर्ल्स् इति वदति। मुक्तम् इत्युक्ते पर्ल् संस्कृतभाषायां तदपि ददाति। न केवलं तत् पुनः विद्रुमस्य च विद्रुमस्य इत्युक्ते पगडम् इति वदन्ति तेलुगु भाषायाम् अहं न जानामि मुत्यालु पगडालु इति वदन्ति। मुक्तानां विद्रुमस्य च ददौ राजा सुसमृष्टः कन्याधनम् अनुत्तमम्। एवं कन्याधनम् अत्युत्तमं किमर्थम् एतत् ददाति इत्युक्ते सुसंहृष्टः अतीव सन्तुष्टः राजा जनकः इति। दत्वा बहुविधं राजा समनुज्ञाप्य पार्थिवं। सम्यक् अनुज्ञाप्य नाम दशरथमपि अनुज्ञां दत्वा प्रविवेश स्वनिलयं मिथिलां मिथिलेश्वरः मिथिलानगरं मिथिलेश्वरः जनकः आगच्छति।
राजापि अयोध्याधिपतिः सह पुत्रैः महात्मभिः अग्रे गच्छति अयोध्यानगरं प्रति। ऋषीन् सर्वान् पुरस्कृत्य अग्रे ऋषयः भवन्ति, गच्छति स्म। जगाम स बलान्वितः, इदानीं सैन्यबलमपि सिद्धं भवति गन्तुं। गच्छन्तं तु नरव्याघ्रं सर्षिसङ्गं स राघवम्। गच्छन्तं नरव्याघ्रं नाम दशरथः गच्छन् अस्ति। कथं? ऋषिसङ्गैः सह अस्ति दशरथः नरव्याघ्रः। पुनः स राघवः नाम रामेण सह अस्ति दशरथः। तदा किम् अभवत्? गच्छन्तं दशरथं सर्षिसङ्गं स राघवं घोराः पक्षिणः वाचः व्याहरन्ति समन्ततः। नाम घोरशब्दः पक्षिणः आकाशे वदन्ति स्म, वचनानि वदन्ति, शब्दान् कुर्वन्ति पक्षिणः। कीदृशशब्दान्? घोरान् इत्युक्ते एतत् भयङ्करं किमर्थं श्रुतम् इति आश्चर्यं भवति। भौमाश्चैव मृगाः, इदानीं खेचराः पक्षिणः घोरशब्दान् कुर्वन्ति, भूमौ मृगाः सर्वे गच्छन्ति स्म प्रदक्षिणम्, इत्युक्ते प्रदक्षिणं गच्छन्ति ते दक्षिणतः। एतत् सर्वं किम् एतत् इति तस्य किञ्चित् भयं, किञ्चित् आश्चर्यं भवति दशरथस्य। तान् दृष्ट्वा राजशार्दूलः वसिष्ठं परिपृच्छति। असौम्याः पक्षिणः, एतत् ते सौम्याः, सुन्दरं तत् ध्वनिः नास्ति अत्र, घोराः इत्येव शृणोमि। मृगाश्चापि प्रदक्षिणाः भवन्ति, दक्षिणतः गच्छन्ति, एतत् किम् एतत् इति वदति। किमिदं? हृदय उत्कम्पि मनः मे विषीदति इति वदति। मनः अपि विषादं प्राप्नोति नाम दुःखं प्राप्नोति, हृदयमपि कम्पनं प्राप्नोति, किम् एतत् सर्वम् इति वदति। राज्ञः दशरथस्य एतत् श्रुत्वा वाक्यं महान् ऋषिः नाम वसिष्ठः उवाच मधुरां वाणीं श्रूयताम् अस्य यत् फलम् अस्ति अस्य उपस्थितं भयं घोरम्। अत्र एकं भयं घोरम् उपस्थितम् अस्ति। तदेव दिव्यं पक्षिमुखाच्युतं, पक्षिमुखात् आकाशे यत् श्रुतं तस्य अर्थः अस्ति एकं भयं घोरम् उपस्थितम्। मृगाः प्रशमयन्ति एते मृगाः दक्षिणम् एवं कुर्वन्ति इत्यस्य अर्थः अस्ति मृगाः तु भयस्य प्रशमनं कुर्वन्ति, इत्युक्ते शान्तं कुर्वन्ति मृगाः। भयम् अस्ति परन्तु मृगाः किं कुर्वन्ति? प्रशमयन्ति। अतः भवान् चिन्तां मा करोतु इति वदति। सन्तापः त्यज्यताम् अयं सन्तापः नाम इदं भयं त्यज्यताम् इति वदति। कः? वसिष्ठः वदति। तेषां संवदतां, तत्र एवं सम्भाषणं कुर्वन्तः ते तस्मिन्नेव समये तत्र वायुः प्रादुर्बभूवः। कथम् आगच्छति वायुः? कम्पयन् मेदिनीं, भूमिमपि कम्पयन्, सर्वां भूमिं कम्पयन् इव आगच्छति वायुः। पातयन् च महाद्रुमान्, महावृक्षान् अपि भूमौ पातयति वायुः। अतिवेगेन घोरशब्देन वायुः अपि आगच्छति। तमसा संवृतः सूर्यः अपि तमसा संवृतः भवति, नाम प्रकाशः अपि न दृश्यते इति अर्थः। सर्वे नावेदिषुः दिशः, इत्युक्ते पूर्वादिक् कुत्र अस्ति उत्तरादिक् कुत्र अस्ति इति न जानन्ति एते। यतः
तमसा आवृतं किल सूर्यः अपि इदानीं द्रष्टुमपि न शक्नुवन्ति किञ्चित् भस्मना च आवृतं सर्वं सम्मूढमिव तद्बलं तत् सैन्यबलं यथा भस्मः भवति अग्नेः तथा सर्वम् आवृतमिव भवति किञ्चित् किञ्चित् पश्यन्ति किञ्चित् न पश्यन्ति वसिष्ठ ऋषयश्च अन्ये राजा च ससुतः तदा ससंज्ञाम् इव तत्र आसन् सर्वम् अन्यत् विचेतनम् सर्वम् अन्यत् सैन्यबलं तत्र विचेतनम् अभवत् नाम संज्ञा अपि नास्ति द्रष्टुं न शक्नुवन्ति चिन्तयितुं न शक्नुवन्ति घोरम् अस्ति सर्वं परन्तु वसिष्ठः द्रष्टुं शक्नोति स्थातुं शक्नोति संज्ञां न हासते न जहाति सर्वे अपि अप्रमत्ताः भवन्ति ऋषयः अपि अप्रमत्ताः भवन्ति राजा दशरथः अपि स्थातुं शक्नोति ससुतः सुताः अपि ससंज्ञाः भवन्ति नाम एते सर्वे अपि ससंज्ञाः भवन्ति परन्तु तत्र आसन् सर्वम् अन्यत् तत्र आसन् सर्वम् अन्यत् एते ससंज्ञाः आसन् परन्तु सर्वम् अन्यत् विचेतनम् तस्मिन् तमसि घोरे इत्युक्ते तस्मिन् अन्धकारे घोरे यथा सूर्यप्रकाशः न दृश्यते तस्मिन् घोरे अन्धकारे भस्मचन्ना इव सा चमूः सा सैन्यं कथं भवति इत्युक्ते यथा अग्नेः उपरि धूमः भस्मचन्नं करोति किल अग्निः न दृश्यते किल तथैव सैन्यं न दृश्यते इति अर्थः ददर्श भीमसङ्काशं तदानीं पश्यन्ति वसिष्ठप्रमुखाः ये ससंज्ञाः भवन्ति ते पश्यन्ति किं पश्यन्ति भीमसङ्काशं नाम घोरसदृशं जटामण्डलधारिणं जटा अस्ति मण्डलमस्ति तत् धृत्वा आगच्छति कः भार्गवः जामदग्नेयः आगच्छति नाम परशुरामः आगच्छति पश्यन्ति ते भार्गवं जामदग्नेयं राजविमर्दनम् एषः परशुरामः सामान्यः नास्ति राजविमर्दनम् इत्युक्ते राजानामपि महाराजानामपि विमर्दनं नाम मारयति नाशयति क्षत्रियकुलमपि नाशनं करोति एषः परशुरामः इत्युक्ते अत्रापि भयं यत्र यत्र क्षत्रियाः भवन्ति तेषां सामान्यतया भयं भवति एव अतः दशरथस्यापि भयं भवति अत्र कैलासमिव दुर्धर्षं कालाग्निमिव दुस्सहं कैलासम् अटैक् कर्तुं दुर्दर्शं कर्तुं यथा कष्टं भवति दर्शयितुं कर्तुं यथा कष्टं भवति तथा दुर्दर्शः सः परशुरामः यथा कालाग्निः दुस्सहं भवति सहितुं न शक्नुमः तथा दुस्सहं ज्वलन्तमिव तेजोभिः दुर्निरीक्ष्यं पृथग्जनैः तं द्रष्टुमपि तावत् सुलभं नास्ति तेजोभिः दीप्तमानः भवति सः तस्य स्कन्धे किम् आसज्य नाम लग्नं भवति किं तत्र सज्जमानम् अस्ति इत्युक्ते परशुः इत्युक्ते अस्त्रं शस्त्रं परशु भवति सामान्यमपि नास्ति तत् सः पुनः विद्युत् गणोपमं धनुः अपि भवति तस्य स्कन्धे परशुः अपि भवति परशुं च आसज्य नाम धृत्वा धनुः अपि अस्ति कीदृशम् अस्ति धनुः विद्युत् गणोपमं यथा आकाशे विद्युत् प्रकाशते तथा धनुः अपि तथा प्रकाशते सामान्य धनुः नास्ति इति अर्थः प्रगृह्य शरम् उग्रं शरम् इत्युक्ते बाणः अपि अतीव उग्रं
नाम डेञ्जरस्. त्रिपुरघ्नं यथा शिवं, यथा भगवान् शिवः त्रिपुरघ्नं, त्रिपुरं यथा हननं कर्तुम् उद्यतं शिवः यथा भवति, शिवः तथा तं दृष्ट्वा घोरसङ्काशं, भीमसङ्काशम् इत्युक्ते अत्यन्तं घोरं, तं ज्वलन्तमिव पावकं यथा अग्निः ज्वलति तथा सं दृष्ट्वा वसिष्ठप्रमुखाः विप्राः जपहोमपरायणाः सङ्गताः मिलित्वा मुनयः सर्वे सञ्जल्पुः अथो मितः. मितः इत्युक्ते परस्परं सञ्जल्पन्ति, जल्पनं कुर्वन्ति परस्परं. के? वसिष्ठप्रमुखाः. ये ते अन्ये जपहोमपरायणाः भवन्ति, मुनयः, ते सर्वे किं वदन्ति परस्परम् इत्युक्ते कच्चित् पितृवधामर्षि इत्युक्ते परशुरामः तस्य पितुः वधमासीत् किल. पूर्वम् एक क्षत्रियः तस्य पितुः वधं करोति स्म. तत्र तस्य उग्रं क्रोधं एतादृशम् आगच्छति परशुरामस्य, तदेव अमर्षि इत्युक्ते मर्षणं सहितुं न शक्नोति क्रोधम्. अमर्षि इत्युक्ते he cannot control his anger. कच्चित् पितृवध अमर्षि means amarshi means uncontrollable due to the event that happened earlier. Kshatram notsadayishyati. Utsadayishyati ityukte nashayati. Kachit na nashayishyati kshatram ityukte kachit, hope he does not destroy the kings again is what he's thinking. Because here we are surrounded with kings. Hope he does not destroy these people, because he cannot control that sadness he went through, the anger and the sadness is what is. Kachit pitruvadhamarshi kshatram notsadayishyati purvam kshatravadham krutva gata manyuhu gata jwaraha. Purvam kshatravadham krutva, so he destroyed all the kings before. Kshatrasya utsadanam nama nashanam. Bhuyah na kalu asya chikirshitam. He's not doing this again, right? That's what they think. Bhuyah na kalu. Na kalu means, right? He's not doing this again. Bhuya means again. Chikirshitam means he doesn't want to do this again. Chikirshitam wants to do it. Chikirsha, kartum ichha. Na chikirshati kila punaha iti te आश्चर्यं चिन्तयन्ति परस्परं. क्षत्रस्य उत्सादनं नाशनं भूयः न खलु अस्य चिकीर्षितम्. एवमुक्त्वा अर्घ्यम् आदाय, अर्घ्यं भार्गवं भीमदर्शनम् अर्घ्यं ददति ते सर्वे ऋषयः. इत्युक्ते सत्कारपूर्वम् आदरणं कुर्वन्ति ऋषयः इति अर्थः. कथं ते सत्कारं कुर्वन्ति? राम राम इति मधुरं वाक्यम् अब्रुवन्. अत्र राम इत्युक्ते परशुराम. अत्र रामद्वयम् अस्ति. अत्र वाक्यम् अब्रुवन्. किं वदन्ति वाक्यं? प्रतिगृह्यतु त्वां पूजां, तां वदन् मधुरं वाक्यम् अब्रुवन्. प्रतिगृह्य तां पूजां प्रतिगृह्य प्रतापवान् रामः इत्युक्ते परशुरामः. अत्र प्रतापवान् रामः इत्युक्ते रामः जामदग्न्यः इति अर्थः अस्ति. परन्तु सः रामः अभ्यभाषत. कम् अभ्यभाषत? रामं दशरथम् अभ्यभाषत. So it's a bit you have to pay attention here. Ramah Ramam vadati ityukte Parashurama Sriramam Dasharatham Dasharathim vadati iti artha. That's why that Visheshana Padam is added. Ramah Jamadagnyah Ramam Dasharathim Pratapavan ityukte Parashurama Abhyabhashata Kim vadati Ramam vadati Agatya. So directly he talks to Rama. He doesn't talk to anyone. It's a wonder. So Parashurama comes and wastes no time talking to nobody. He just talks directly to Sri Rama.
See what he says is just a wonder. Rama Dasharathe Veera Viryam te Shruyate Adbhutam. I heard many things about your valor. That's what he says. Rama Dasharate Veera Viryam te Shruyate Adbhutam Dhanusho Bhedanam Chaiva Nikhile Namaya Shrutam. You have broken that great bow, I heard. Entirely. Nikhilena means the entire bow you have broken, I heard. Means that's not ordinary feat. Tad adbhutam achintyam cha bhedanam dhanushas tatha tachrutva aham anupraptaha dhanurgruhya aparam shubham. I got an other great bow with me. That's what he says. Aparam dhanuhu shubham, extraordinary shubham. Aham anupraptaha, I got here right now. That's what he says. Having heard that adbhutam achintyam bhedanam dhanushaha tatha yatha bhavan krutavan tat idam gora sankasham jamadagnyam mahadhanuhu. This dhanuhu is jamadagnyam. It got from jamadagni. Purayasva sharena eva swabalam darshayasva cha. Show me your strength. That's what he says. Commands Parashurama here. Purayasva sharena. Fill this bow with an arrow, he says. Purayasva sharena banena eva swabalam darshaya. Swabalam, swasya balam darshaya. He Rama iti vadati. Tadaham te balam drushtva. Aham tava balam drushtva. Dhanushopi asya purane. Dhanusha purane puranamapi drushtva. Dvandva yuddham pradasyami. I will give you dvandva yuddham. If you are worthy of me, I will fight with you. After that, after you show me your strength, I'll fight with you. So that's what he challenges. Virya shlagyamaham tava virya shlagyamaham drushtva. Means let me see it. That's what it's very powerful what he says. Then not only that, having seen that, then I will fight with you. I will dvandva yuddham pradasyami. Horrible. I mean, this is just amazing what he says. Tasya tadu vachanam shrutva raja dasharataha tada. Rama is like, king is there, so he is vinayam, because he shouldn't be speaking, no, when king is there. So he holds for some time. Then Dasharatha will say, Vishanna vadanaha dinaha dukkha vadanaha bhavati Dasharataha dinaha bhavati pranjalihi vakyam abravit anjalim ghatitva Dasharatha vadati kshetra roshat. You are angry with kshatriyas. Kshetra roshat prashantaha tvam brahmanaha mahatapaha. Hope you become prashantam from that anger, he says. Balana mama putranam abhayam datumarhasi. Mama putraha balaha abhayam datumarhasi. You can grace them with abhayam, sharanam, like that. Kshetra roshat prashantastvam brahmanascha mahatapaha balanam putranam abhayam datumarhasi bhargavanam kule jataha swadhyaya vratashalinam sahasrakshe pratignyaya shastram prakshiptavanasi. Yada deva indraha asti tasya samipe bhavan shastram kshiptavan kila idanim swadhyaya vratam karoti kila bhargavanam kule jataha bhavan kila Sattvam dharma paraha bhutva kashyapaya vasundharam api dattavan kila bhavan gatavan kila purvameva sarvam mahim jitva vasundharam bhumim jitva sarvan kshatriyan nashanam krutva kashyapaya bhumim dattva vasundharam krutsnam vasuram dattva vanam upagamya mahendra krutaketanaha. Mahendra parvatameva ketanam krutva nama gruham iva krutva tatra nivasam krutavan kila mama sarva vinashaya sampraptaha tvam mahamune na cha
न च एकस्मिन् हते रामे सर्वे जीवामहे वयम्. भवान यदि एकं रामं हते रामे नाम यदि भवान हन्तुम् इच्छति मम रामं तर्हि सर्वविनाशं भवति. किमर्थम् इत्युक्ते एकः रामः रामे हते सर्वे वयं न जीवामः इति वदति. न जीवामहे वयं, न इति अत्र अस्ति. न जीवामहे वयं सर्वे. यदि राम न जीवति वयं सर्वे अपि न जीवामः इति वदति. ब्रुवति एवं दशरथे. दशरथः वदति किल, जामदग्न्यः प्रतापवान् अनादृत्य तु तद्वाक्यं राममेव अभ्यभाषत. He just ignores Dasharatha. Again he talks to Rama only. That's a wonder of Parshurama. Anadrutya ityukte adaranam na karoti Dasharathasya vakyam. Ramameva abhyapashata. Now Rama will get a little bit angry now, because how can you ignore my dad? And because he has to speak now. He may see what he says to Rama. It's a wonder the way he speaks, Parshurama. Ime dve dhanushi shreshte drivye loka abhipujite. These two bows, there are two bows that are extraordinary. Shreshte divye loka abhipujite drudhe balavati mukhye sukrute sukrutam tatu ubhau dhanadvayam ubhe dve dhanushi vishwakarmana nirmite द्वे अनुसृष्टं सुरैः एकं त्रयंबकाय युयुत्सवे. यदा त्रयंबकः त्रिपुरग्नं नरश्रेष्ठ भग्नं काकुत्स्थ यत्त्वया यत् त्वया भग्नं त्रिपुरग्नः तत् धनुः भो तत् भग्नं कृतं नरश्रेष्ठ काकुत्स्थ यत्त्वया इदं प्रथमधनुः भग्नं कृतं त्वया इदं द्वितीयम् इति वदति. दुर्दर्शम्, impossible to break. विष्णोः दत्तं, पूर्वं शिवेन दत्तम्, इदानीं विष्णोः दत्तं धनुः इति वदति. सुरोत्तमैः दत्तं तदिदं वैष्णवं धनुः राम परपुरञ्जयम्. परपुरञ्जयम् इत्युक्ते शत्रूणां पुरमपि जयति. समानसारं नाम समानबलं, यथा रौद्रेण धनुषा त्विदम् इत्युक्ते शिवधनुः यथा भवति समानसारं भवति काकुत्स्थ. तदा तु देवताः सर्वा पृच्छन्ति स्म पितामहं. पितामहं देवताः सर्वा पृच्छन्ति स्म. शितिकण्ठस्य विष्णोः वा बलाबल निरीक्षया. बलाबलं ते तयोः मध्ये बलं कस्य अधिकमिति ते चिन्तयन्ति. तदानीं देवताः अभिप्रायं तु विज्ञाय देवतानां पितामहः किं कृतवान्, सः विरोधं जनयामास तयोः सत्यवतां वीरः. तयोः मध्ये विरोधं जनयामास सः पितामहः. अत्र किञ्चिदेव अस्ति, समापयामः एतत्. 75तमः सर्गः. विरोधे तु महत् युद्धम् अभवत् रोमहर्षणं. तयोर्मध्ये युद्धम् अभवत् शिवविष्णोर्मध्ये. शितिकण्ठस्य विष्णोश्च परस्पर जयैषिणोः. तदा तु जृम्भितं शैवं धनुः भीमपराक्रमं, क्षम्यतां, धनुः भीमपराक्रमं जृम्भितं शिवं. शिवधनुः किम् अभवत्, फ्रोजन्. जृम्भितं नाम फ्रोजन्. हुङ्कारेण महादेवः स्तम्भितः अथ त्रिलोचनः देवैः तदा समागम्य सर्षिशङ्गैः सचारणैः. तदानीं हृङ्कारं यदा करोति महादेवः तदा त्रिलोचनः, तदा ते भीताः सर्वे अपि देवाः प्रशमं तत्र याचितौ. So they all requested to both of them to calm down. Then they
they both of them calmed down. Jagmatuhu tau surottamau jumbritam taddanul drishtva shaivam. Then they stopped the war. And then Shaivam Dhanu went to, where it goes, the next description is there. Jrumbitam tadanu dushtva Shaivam Vishnu parakramaihi adikam menire Vishnum devaha sarshiganas tatha. Because this bow was frozen, they felt Vishnu is greater. That is what they felt. But for both of them, they feel equal. But these devas have this comparison. Adikam menire Vishnum devaha sarshiganas tatha. They just thought like that. Dhanu rudrastu rudrahatu sankruddaha videheshu mahayashaha devaratasya rajarshehe dadau haste sasayakam. Along with the bow, arrow, Rudra, Lord Shiva, gave it to Videha Raja Devarataha. Devarata is the king, and he gave it to him to keep it there. Nyasapurvam means you keep it with you, like that type of thing. Idam cha Vaishnavam Rama Dhanuhu Parapuranjayam Ruchike Bhargave Pradadatu Vishnu. Ruchika Maharshi asti Bhargava. See, Ruchika Maharshi's son is Jamadagni. Jamadagni's son is Parshurama. So Parshurama's granddad, it was given. That's why it came to Jamadagni also. But what happened was, Jamadagni does the tapaha, keeping all these weapons away. That is when one Kshatriya king kills Parshurama's dad, and that's why Parshurama gets angry and he destroys all. So that's a story, different story, but I'm just giving you a context here. So Ruchike Bhargave Pradadat Vishnuhu sa Nyasamuttamam dadati sma Vishnuhu. Ruchikastu kim krutavan Mahateja putrasya apratikarmanaha piturmama. He gave it to his son, Ruchika's son, that is my dad. Pituhu mama dadau divyam jamadagnehe mahatmanaha. Jamadagnehe nama tasya munehe jamadagnehe mahatmanaha nyasta shastre pitari. When my dad gave up all the weapons and doing the tapobalam, nyasta shastre pitari me tapobala samanvite Arjunaha vidade mrutyum prakrutam buddhim asitaha. Kiratavirda Arjunaha. There is a king called Kiratavirya Arjunaha. That king killed my dad like a stupid fellow. Buddhim asitaha, like prakrutam buddhim means like an ordinary, he didn't even know what he was doing, like that. Ordinary, he was not in his own mind. That is what? Prakrutam buddhim asitaha. Vadam apratimarupam tu pituhu shrutva sudarunam. I heard the death of my dad, and then it was so horrible. Sudarunam shrutva apratirupam. That is, I can't even comprehend how that vadam happened. That's what it says. So, Kshatram Utsadayam Rosha Jatam. Rosha Jatam Jatamanekashaha. Rosha Jatam Kshatram Utsadayam. So that's why I destroyed the kingdoms. Prithivim cha akhilam prapya. I conquered all the earth. Prapya Kashyapaya Mahatmane Yajnasya Ante Idam Rama Dakshinam Punya Karmane Datva Mahendra Nilayaha Tapobala Samanvitaha. So I gave all this to Kashyapa and I went to Mahendra Parvata. There I started to live. Shrutva tu dhanusho bhedam tatoham dhrutamagataha. I heard you broke that bow, and then I came quickly. Dhrutamagataha, shigramaham agatavan. Tadeva Vaishnavam Rama Pitrupaitamaham Mahat. So this is that bow, which is the second greatest one.
There are only two great bows on this, in this universe. Tadevam Vaishnavam Rama Pitru Paitamaham Mat Pitru Maitamaham Mahat Kshetra Dharmam Puraskrutya Grunishva Dhanuruttamam. So take up your kingly dharma and grab this bow and show me your power. That's what it says. Kshetra Dharmam Puraskrutya Grunishva Dhanuruttamam Yojayasva Dhanushreshte Sharam Parapunjayam Banam Atra Yojayasva. Let me see how, whether you can put the arrow in this and pull it. Yadi Shaktosi, if you are capable of this. Yadi Shaktosi Kakustha Dvandvam Dasyami Te Tataha. Tataha means then. If you are capable, I will fight with you. Yadi Shaktosi Kakustha Dvandvam Dasyami Dvandva Yuddham Dasyami Te Tataha. Iti Panchasaptatitama Sargaha. Mangala Shloke. Om Sarve Bhavantu Sukhinah Sarve Santu Niramayaha Sarve Bhadrani Pashyantu Ma Kaschid Dukkha Bhag Bhavet. Om Shanti Shanti Shanti. Hari Om. Namo Namaha. धन्यवाद Dhanyawad. Namo Namaha. धन्यवादः महोदय। Dhanyawad. Namaste.